शुक्रः श्याला समृद्धिरस्तथा एतान् हन्तुमिच्छामि नतोऽपि मधुसूदन अपि त्रैलोक्ये राजस्य हेतु किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीति स्यात् जनार्दन पापमेवाश्येतस्मान् हत्वैतान् आततायिनः तस्मान्नर्हा वयं हन्तुं धार्तराष्ट्रान् संबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोको पार्थचेतसः कुलच्छेदं दोषं मित्रद्रोहे च घातकं कथं न ज्ञेयमस्माभिः पापादस्मन् निवर्तितुं कुलच्छकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षे प्रणशन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति विद्रोहेषां लुप्तपिण्डोदकप्रियः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मः कुलधर्माश्च शाश्वताः उत्सवकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुषम् अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः यदि माम् अप्रतीकारम् आशस्त्रशस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तस्मै क्षेमतरं भवेत् संजय उवाच एवम् उक्तार्जुनः सङ्ख्ये रथोपस्थ उपविशत् वृषिज्य सहस्रं शोकं संविद्यमानः ॐ तत्सदिश्रीभगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ईशो हरे कृष्णा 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 हरे हरे राम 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 हरे हरे। जिन लोगों को बोलना है मैं उनको पोस्ट बनाता जाऊंगा। शेटी शुक्ला माता जी हैव मेड अ पोस्ट, प्लीज बी रेडी फॉर सेकंड चैप्टर। प्लीज टू सेकंड चैप्टर to Gurudev माता जी। आर यू रेडी फॉर सेकंड चैप्टर? शोइंग इतना टाइम तो नहीं लगना चाहिए। ओके सो आई एम शोइंग। Yes, please start. संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकशमलमिदं विश्वे सम्पस्थितम् अनार्यजुष्टम् अस्वर्गम् अकीर्तिकर्मर्जुन। क्लेब्यमास्मगनो पार्थ नैतत्त्वयुपपद्यते शूद्रं हृदय दौर्बल्यं तत्त्वतिष्ठ परन्तप। अर्जुन उवाच कथं भीष्मः सङ्ख्ये द्रोणः च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। गुरून् हत्वा श्रेयो भोक्तुं भैक्षिमपीह लोके हत्वार्थकामस्तु गुरुं भुञ्जीय भोगान् प्रथितान् न चेद्विपः कतरो गरीयो यद्वा जयेत्यति वा जयेयुः याने हत्वा न विशापस्तेव स्थिता प्रमुखे धार्तराष्ट्रः। कार्पण्यदोषोपहतः स्वभावः पृच्छामि धर्मसम्मुखचेतः यश्रेयस्य निश्चितं रुकितन्ते शिष्यस्तेऽहं शाधिमां प्रपन्न न हि प्रपश्यामि महात्मन्यत् यच्चोकं चोषणमिन्द्रियाम्
अवाप्तपूर्वसपत्नकृतं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्ता ऋषिकेशं पुराकेशः परन्तपः न योत्स्यति गोविन्दं तूष्णीं बभूवः। तमुवाच ऋषिकेशः सन्नेव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोचनं शोचस्त्वं प्रज्ञावादांश भाषसे गतासून् शोचन्ति पंडिताः। न त्वेवं जातु नासं न प्रेमे जनाधिपः न चैव न भविष्यामः सर्वे यतः देहोऽस्मिन् यथा देहे कौमारं यौवनं जरं तथा देहान्तरप्राप्तिरस्तत्र न ह्रियते। मात्र स्पर्शस्तु कौन्तेय शीतोष्ण सुख दुःखदा आगामिपायिनो नित्यस्तां विश्वस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखं सुखं धीरं सोमृतत्वाय कल्पते। नासतो विद्यते भगो न भगो विद्यते सतः उभयोरपि दृष्टुं तस्तन्योस्तत्त्वदर्शिभिः। अविनाशी तद्विद्धि येनं सर्वमिदं ततं विनाशम् अवस्यस्य न कश्चित् कर्तुमर्हति। अन्तमन्तिमेति भक्तिः शरीरिणः अनाशीनो प्रमेयस्य तस्मात् युध्यस्व भारत। ये एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नान्यं न मन्यते। न जायते म्रियते वा कदाचिन् नान्यं भूत्वा भविता वा अजो नित्यः शाश्वतो हि पुराणो न हन्यते हन्यते शरीरे। वेदा विनाशिनं नित्यं य एनम् अजमव्ययम् कथं सः पुरुषः पार्थ कं घात्यति अन्तिकम्। वासांसि जीर्णानि यथा नवानि गृह्णाति न तोपराणि तथा शरीराणि जीर्णानि अन्यानि संयाति नास्ति देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्तापो न शोष्यमारुतः। अचेतयोऽयम् अप्रेतशोष्य एव च नित्यः सर्वगतः स्थाणोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयम् अविकारोऽयम् उच्यते तस्मात् एवं विदित्वैनं न शोधमर्हसि। अतः चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुं शोचितुम् अर्हसि। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्मकृतस्य च तस्मादपरिहर्हार्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानिध्यानि व्युपत्कृता परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवत् चैनमन्यः शृणोति श्रुत्वा केनं वेद न चैव कश्चित्। देहिं नित्यमवध्योऽयं देहि सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मपि चावेक्ष्य न विकम्पतुमर्हसि धर्म्याधियुद्रक्षेयोन्यक्षत्रेस्न विद्यते। यदक्षया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धवीरशः। अथ चेत् धर्मं संग्रामं न कर्ष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापं वाप्स्यसि। अकीर्तिं चापि भूतानि कथिष्यन्ति ते व्ययम् सम्भावितस्य च कीर्तिर्वर्णततिरच्युते। भयाद्रनातु परतं वंसन्ते त्वं महारथः येषां च त्वं बहुमतो भूत्वा यास्यसि भागवत्। अवाच वादं च बहून् वदिष्यन्ति तवान्तः निन्दन्तस्तव सामर्थ्य ततो दोत्तरं नु किम्। अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसि महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय निश्चयः। कृत्वा लाभालाभो जयाजयो ततो युद्धाय युज्यस्व नैव पापं वाप्स्यसि। एषा ते नेता साम्ये बुद्धिर्योगे त्वमाशृणु
बुद्ध्या युक्तो यया पार्थ कर्म बन्धन प्रहास्यसि बैग उठा लो। नेहा विक्रमनाशोऽस्ति मृत्युवायो न विद्यते स्वर्गमप्यस्य धर्मस्य त्रयतो महतो भयात् सायत्रिका बुद्धिः एकेव कुर्वन्नः बहुशः कार्यनताश्च बुद्धिर्यो व्यवसाय यामिकां पुष्पितां वाचं प्रवदन्त्यवपश्चितः विवादरतः पार्थमादित्यस्तीति वादिनः कामात्मनः स्वर्गपर जन्म कर्म फलप्रदां क्रिया विशेष भोगेश्वर गतिं प्रति भोगेश्वर तया प्रणतचेतसां व्यवसायात्मिका बुद्धि समाधो न विधीयते त्रैगुण्यं विषयवेदं निस्त्रैगुण्यं भवार्जुन निर्द्वन्द्वो नित्य सत्त्वस्तो निर्योग क्षेम आत्मा यावनर्तुदुपाने सर्वतः संप्लुतोदके ताहं सर्वेषु वेदेषु ब्रह्मविद्स्ते विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते सङ्गोऽस्त्वकर्मणे योगस्थः कुरु कर्माणि सङ्गं त्यक्ता धनञ्जय सिद्धो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरः बुद्धि योगात् धनञ्जय बुद्धौ शरणम् एक समाधि पर फल हेतवः जो समाधि पर चढ़ाया गया है वो गुरु बुद्धि युक्तो जहाति न उभय सुकृत दुष्कृते तस्मात् योगः युज्यस्व योगः कर्म सुकौशलम् कर्मजं बुद्धि युक्ता हि फलं त्यक्ता मनीषिणः जन्म बन्ध विनिर्मुक्तः पदं गच्छन्ति करामे यदा ते मुकलिबुद्धिर्गति तरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य च उस समय रखे होंगे श्रुति विप्रतिपन्ना ते यदास्यास्यति निश्चला समाधावचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच सिद्धप्रज्ञस्य का भाषा समाधिस्केशवा स्थितिधि किं प्रभाषेत किमासीत् बंद कर लो विशाखा, मच्छर आएगा। श्री भगवान उवाच प्रजहाति यदा कामः सर्वात् पार्थमनुगतान् आत्मनैवात्मना तुष्टः स्थितप्रज्ञस्तोच्यते दुःखेषु नुदिग्मनः सुखेषु विगतस्पृहा वीतरागभयक्रोधः स्थितिधीर्मुनिरुच्यते यः सर्वत्रान्विस्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहर्ते चापि कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो हि कौन्तेय पुरुषस्य विपश्चिता इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयापुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषमुक्तेस्तु विषयेन इन्द्रियैश्चरन् आत्मविषयविधेयात्मक साधनमधिगच्छति प्रसादे सर्वदुःखानाम् आनयस्योपजायते सनचेतसो हि आशु बुद्धिः पर्यवतिष्ठति नास्ति बुद्धिर्युक्तस्य न च युक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतो सुखम् इन्द्रियाणि चरतां यन्मतीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्पसि तस्मात् अस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने आपूर्यमाणम् अचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति त्वद्वत् कामयं विशन्ति सर्वे स शान्ति आप्नोति न कामकामी विहाय कामानिह सर्वान् पुमान् शरति निःस्पृहा निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः नैनं प्राप्य विमुह्यति स्थित्वां स्यामन्तकालेऽपि ब्रह्मनिर्पृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे सांख्य योगो नाम द्वितीयोऽध्याय
हरे कृष्ण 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 हरे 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 राम हरे राम हरे Very nice. Now, worship Anvi Mataji, please. अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भान् नैष्कर्म्य पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य अकर्मकृत् कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्वेन्द्रियाणि मनसा नियम्यते अर्जुन कर्मेन्द्रिय कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः यात्रापि च ते न प्रसिद्धेत कर्मणः यज्ञार्थात् कर्मणो अन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तिसङ्गः समाचर सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविश्वध्वम् एष वोत्तिष्ठ कामधु देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयपरमवाप्स्यतः इष्टान् भोगानि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्ते तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति ह्यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्व आत्मरतिरेव स्यात् आत्मतृप्तिश्च मानवः आत्मन्य एव च सन्तुष्टस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म कर्माप्नोति पुरुषः कर्मण्येव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहम् एवापि सम्पश्यन् कर्तुमर्हसि यद्यद् आचरति श्रेष्ठस्तत् एवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यं न वर्तेयं जातु कर्मण्यतन्द्रियः मम वर्तन्ते मनुष्या पार्थ सर्वशः उत्सिदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तश्चिकीर्षु लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणाः गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृतस्नविदो मन्दान् कृतस्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यात्मचेतसा निराशे निर्ममो भूत्वा युध्यस्व विगतज्वर ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः
ये त्वेदत् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सद्विज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषव्यवस्थितौ तयोर्न वशमागच्छेत् तौ हि यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मासनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केनं प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवान् उवाच कामेश क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेनम् इह वैरिणम् धूमेन विहते वह्निर्यथादर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिः अस्यधिष्ठानमुच्यते एतद्विमोह्यत्येष ज्ञानम् आवृत्ति देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परमं मनः मनस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्थाभ्यात्मानमात्मनः जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा। बहुत सुंदर बहुत सुंदर। अभिषेक प्रभु अब 4th चैप्टर करेंगे। यस प्लीज अनम्यूट योरसेल्फ। हरे कृष्ण प्रभु जी। श्री भगवान उवाच इमं व्यवस्थते योगं प्रोक्तवानम् अव्ययं व्यवस्वान् मन्वे प्राह मनु इक्ष्वाकवे प्रवृत एवं परंपरा प्राप्तम् इमं राजर्षयो विदुः स कालिने महता योगो नष्ट परन्तपः स एवायं मया तेद्य योग प्रोक्तः पुरातनः भक्तोऽसि न सखा चेति रहस्यम् एतत् उत्तमम्। अर्जुन उवाच अपरं भवतु जन्म परं जन्म व्यवस्थतः कथम् एतत् विजानीयात् त्वमादौ प्रोक्तवान् इति। श्री भगवान उवाच बहुन्मे व्यतीतानि जन्मानि तव चार्जुन तन्याः वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन् अव्यात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय स्वयम्भुवम् आत्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति सोऽर्जुन। वितारक भयक्रोधं मन्म्यहं माम् उपासिता बहो ज्ञान तपसा भूता मद्भावम् आगतः यथा मां प्रपद्यन्ते तांस्तथैव च भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्य पार्थ सर्वशः कांशत कर्मणा सिद्धिर्यजते क्षिप्रमे मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्णे मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्धि कर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिः स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वोरपि मुमुक्षुभिः कुरु कर्म तस्मात् त्वं पूर्वोत्तरं कृतम्। किं कर्म किं अकर्मेति कवयोऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षया शुभात्। कर्मणोऽपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्य अकर्म ये पश्चित् कर्म अकर्माणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तः कर्मकृतः। यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिता ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितः बुधाः
त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यपि प्रवृत्तोऽपि न किञ्चित् करोति सः निराश्रय चित्तात्मा त्यक्त सर्वपरिग्रह शरीरं केवलं कर्म कुर्वन् नाप्नोति किल्बिषाम् यत्रेच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धः असिद्धो च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतः स यज्ञायाचरितं कर्म समग्रं प्रविलीयते ब्रह्मपर्णं ब्रह्म हविर्ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्य ब्रह्मकर्म समाधिना दैवम् एवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञा अपरे यज्ञे नयोपजुह्यते श्रोत्रादीनिन्द्रियान् अन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान् अन्य इन्द्रियाग्निषु सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपते द्रव्ययज्ञस्तपो यज्ञास्तथापरे स्वाध्यायज्ञानयज्ञाश्च यतः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा अपरे प्राणापानगतिरुद्ध्वा प्राणायाम परायणः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदो यज्ञशपितकल्मषा यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् नायं लोकपुस्ते अज्ञस्य कुतुन्यः कुरु सत्तमा एवं बहुविधा यज्ञा विदता ब्रह्मणो मुखे कर्म जान्विद्धि तान् सर्वान् एवं ज्ञात्वा विमुक्ष्यसे श्रेयान्त्रपयात् यज्ञाने याज्ञ परन्तप सर्वकर्मफलं पार्थ ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः दर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतेन अशेषाणि द्रक्ष्यस्यात्मन्यथो मयि अपि चेत्सि पापेभ्यः सर्वेभ्यः पापकृतं सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मविन्दति श्रद्धावा लभते ज्ञानं तत्परसंयुतेन्द्रियज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तनकर्माणि निबध्नन्ति धनञ्जय तस्माद् अज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः शित्वेनं संशयं योगम् अतिष्ठोत्तिष्ठ भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान कर्म संन्यास योग नाम चतुर्थो अध्याय हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे सो आप लोग को मेरी आवाज़ ठीक आ रही है? गूंज तो नहीं रहना जूम पे आवाज़ मेरी? ठीक है, फिर आप करिए प्लीज। श्योर होगा। अर्जुन उवाच सन्न्यासं कर्मणा कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयस्करावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगो पृथक् बालः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत् सांख्ये प्राप्यते स्थानं तद् योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखम् आप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति
योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्नन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न पापेन पद्मपत्रम् इवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा संन्यास्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन् न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मोहयन्ति जन्तवः ज्ञानेन तु तद्ज्ञानं येषां नाशितमात्मनः तेषाम् आदित्यवज्ज्ञानं प्रकाशयति तत्परम् तद्बुद्ध्यस्तदात्मानस्तन्निष्ठस्तत्परायणाः गच्छन्त अपुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्राह्मणे गमस्तिनि शुनि चैव श्वपाके च पण्डितः समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न प्रविश्येत् प्रियं प्राप्य न द्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्य आत्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्य अन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरः विमोक्षणात् कामक्रोधोद्भवं वेगं यः स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामस्तथान्तर्दिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषः छिन्नद्वैधायतात्मानः सर्वभूतहिते रतः कामक्रोधविमुक्तानां यतीनां शतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यांश्चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः विगतिच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तानां यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्म संन्यास योगो नाम पंचमो अध्यायः। हरे कृष्णा कृष्णा हरे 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 राम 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 हरे हरे। बहुत अच्छा, बहुत सुंदर। अथ षष्ठोऽध्यायः। श्री भगवान उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न हि सन्न्यस्तसंकल्पो योगी भवति कश्चन। आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते।
यदा हिनेन्द्रियार्थेषु न कर्मसु अनुषज्यते सर्वसंकल्प सन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत् आत्मैव हि आत्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तितात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्ट्राशमकाञ्चनः सुहृन्मित्रारुदासीनं मुखस्तत्वेषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीर अपरिग्रह शुचौ देश प्रतिष्ठाप्य स्थिरम् आसनमात्मनः नाति उच्छ्रितं नाति नीचं चैलाजिन कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतः चित्तेन्द्रियक्रियः उपविश्यासने युञ्जाद् योगम् आत्मविशुद्धये समं कायाशिरो ग्रीवं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः युञ्जने वां सदात्मानं योगी कृतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नाति अश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार विहरस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्नेवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखम् आत्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोग वियोगं योगसंज्ञितम् स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्पप्रभवान् कामान् त्यक्त्वान् सर्वान् अशेषतः मनसेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैर्परमेद बुद्ध्या प्रतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियम्य तद् आत्मन्यैव वशं नयेत् प्रशान्तिमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषम् युञ्जनेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि न च मे स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी पदमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वास्थितिं चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करम् श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असतात्मना योगो दुष्प्राप इति मे मतिः वशयात्मना तु यतता शक्यो वाप्तुम् उपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति विष्टश्छिन्ना भ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति
एतन्मे संशयं कृष्णात् छेत्तुम् अर्हस्य शेषतः तदन्य संशयस्यास्य छेत्ता नहि उपपद्यते। श्री भगवान उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृतः कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समा शुचिनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते। अथवा योगिनामेव कुले भवति धीमतां तद्धि दुर्लभतरं लोके जन्म यदीदृशम्। तत्कृतं बुद्धिसंयोगं लभते पौर्वदैहिकं यतते च ततो भूय संसिद्धौ कुरुनन्दना। पूर्वाभ्यासेन तेनैव ह्रियते हि वशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मातिवर्तते। प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिम्। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन। योगिनामपि सर्वेषां मद्गतेन अन्तरात्मना श्रद्धवान् भजते युमां समे युक्ततमो मतः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यान योगो नाम षष्ठोऽध्यायः। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। ओके, आर यू स्वामी? यस, यू आर स्वामी। यू वांट टू चैंट सेवेंथ? होपफुली आप कर पाएंगे। आपको अभ्यास है इसका? सेवेंथ का अभ्यास है? ओके, अगर आप ट्राई कीजिए, अगर नहीं हो पाएगा तो फिर दूसरे बात को देगा। करिए प्लीज। श्री भगवान उवाच मय्य आसक्त मनाः पार्थ योगयुज्यन्मदाश्रयः असंशयं समग्रं मां यथा याज्ञस्य तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्यामशेषतः यज्ञात्वा नेह भूयो न्यज् ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यतमाप सिद्ध्यानां कश्चिन्मा वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खमनो बुद्धिरेव च अहंकार इतीयं मे भिन्ना प्रकृतिरष्टधा। अपरेयम् इतस्त्वम् अन्यां प्रकृतिविद्धि मे परां जीवभूतां महाभावो येदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणि उपधार्य अहं कृष्णस्य जगतः प्रभो प्रलयस्तथा। मत्परतरं नान्यत् किंचिद् अस्ति धनंजय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहम् अप्सु कौन्तेय प्रभास्मासि सूर्यजो प्रणव सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मा सर्वभूतानां विद्धि पार्थं सनातनं बुद्धिरव्युक्तमतामस्मि तेजस्तेजस्विनाम् अहम्। बलं बलवतां चाहं कामराग विवर्जितं धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैवे सात्विका भावा राजसात्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैर्येभिः सर्वमिदं जगत् मोहितं नाभिजानन्ति मामेभ्यः परम अव्ययम्। दैवी हेषां गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामीतां तरन्ति ते। न मा दुष्कृतिनो मूढ़ा प्रपद्यन्ते नराधमा मायया अपहृत ज्ञान आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुनः आर्तो जिज्ञासुर अर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त ये विभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रिय।
उदाराः सर्व एवेते ज्ञानी त्वात्मेव मतम् आस्थितः स हि युक्तात्मा माम एवानुत्तमां गतिम् बहुना जन्मना मन्ते ज्ञानवाम्नां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभः कामेस्तैजतेर हतज्ञानः प्रपद्यन्तेऽन्यदेवता तं तं नियम आस्थाय प्रकृत्या निहता स्वया यो यो यां तनुभक्तः श्रद्धयार्चितम् इच्छति तस्य तस्याश्चलां श्रद्धां तामेव विदधाम्यहम् स तया श्रद्धया युक्तस्तस्याराधनम् ईहते लभते च ततः कामान् मयेव विहितान् ईतान् अन्तवन्तुं फले तेषां तद्भवत्य अल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिम् आपन्नं मन्यते माम् अबुद्धयः परं भावम् अजानन्तो ममाव्ययम् अनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको माम् अजम् अव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मातु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पूर्णकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरा मरण मोक्षाया मामाश्रित्य यतन्ति ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूत अधिदैव मां साधियज्ञं च ये विदुः प्रयाण काले पीच मां ते विदुर्युक्तचेतसः ओम तत्सीदति श्री भगवद गीता उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमोऽध्याय। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। बहुत सुंदर स्वामी जी, वेरी गुड, थैंक यू सर। थैंक यू। सभी लोग 12वां अध्याय कर रहे हैं, तरीका नहीं है। भगवान केवल 12वां अध्याय बोले हैं, हम लोग 12वां अध्याय पर नहीं, 8वां अध्याय कीजिए, कुछ गलती होगी तो हेल्प कर दें, कोई दिक्कत नहीं, सीखिए। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदेवं किमुच्यते अधियज्ञ कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं श्रेयोऽसि नियतात्मभिः। श्री भगवान् उवाच अक्षरं ब्रह्म परमं स्वभावो अध्यात्मोच्यते भूतभावोद्भवो क्ररो विसर्गा कर्म संगितः अधिभूतं शरो भावा पुरुषश्चादिदैवतम् अधियज्ञो हमेवात्र देहे देभृतांबर अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नस्तत्र संशयः यं यं वापि स्मरन् भावं त्यजतन्ते कलेवरं तं तमेवेति कौन्तेय तदद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिर्मामेवैषस्य संशयः अभ्यासयोगयुक्तेन चेतसा नाम्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अणोरणीयासमनुस्मरेद्य स्वरस्य धातारमचिन्त्य रूपम् आदित्यवर्णातमसा परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भुवनोर्मध्ये प्राणम् अवश्ये सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्योतवीतरागः
यदीक्षन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वदा संयम्य मनोहृदि निरुद्ध च मूर्धन्याध्यात्मानः प्राणम् अस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नामुपन्ति महात्मानः संसिद्धिं परमां गतः आब्रह्मभुवना लोकः पुनरावर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं तेहोरात्रविदो जनः अव्यक्तादिव्यक्त्या सर्वा प्रवन्त्या आहारगमे रात्र्यागमे प्रलीयन्ते तत्रैव संज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्या आहारगमे परस्तस्तु मामत्तु परस्तस्मातु भावन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सत्नु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहु परमां गतिं यां प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभस्त्वनन्यया यस्तान्तास्थानि भूतानि येन सर्वम् इदं ततम् यत्र काले त्वनावृतम् आवृत्तिं च वियोगिना प्रयाते यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिर्ः शुक्ला षण्मासा उत्तरायणम् तत्र प्रायत गच्छन्ति ब्रह्म ब्रह्मविदो जनः धूमो रात्रिस्तथा कृष्णा षण्मासा दक्षिणायनम् तत्र चन्द्रमसं ज्योतिर्योगी प्राप्य निवर्ते शुक्लकृष्ण गतिर्हिते जगता शाश्वते मतिः एक्या यात्यानावृत्तिम् अन्याया वर्तते पुनः नेते श्रुति पार्थ जनान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अतेति सर्वम् इदं विदित्वा अत्येति तत्सर्वमिदं विदित्वा योगी परम स्थानमुपेति चाद्यम्। वेद पढ़ने से, यज्ञ करने से, तपस्या करने से, दान करने से जो भी पुण्य मिलता है वो सारे योगी को मिल जाता है। ये श्लोक सारे बुद्ध अपने काम का श्लोक है। और उसके बाद ये सब प्राप्त करने के बाद भी योगी परम स्थान यानी कि भगवान के धाम की प्राप्ति करता। और इस समय आप लोग योग कर रहे हैं, अपनी इंद्रिय को भगवान की वाणी को उच्चारण करने में लगा रहे हैं। तो कैसे भी लगे लगा दीजिए। ऋचा तिवारी माता जी कुछ जानती हैं, कुछ बोलना जानती हैं? कौन सा श्लोक? चलो अध्याय कर दिया, 10th अक्षर जा रहा है। ओम सतिति श्रीमद् भगवद गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे अक्षर ब्रह्म योगो नाम 8वां अध्याय। आप किसी का भी कुछ रेडी हो तो मुझे मैसेज कीजिएगा चैट पे, मैं आपको बोलने के लिए बोलूंगा। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। मुझे नहीं पता किसी को कौन सा बोलना आता है, तो जो भी आपको बोलना हो, आपको अभ्यास, आप मुझे मैसेज कीजिएगा, मैं allow you to do that. Now तुंगभद्र माता जी चैंट 9th, सरोनी माता जी वांट्स टू चैंट 18th। उनको स्वर चाहिए 5 लोग बोलते हैं। प्लीज स्टार्ट। श्री भगवान उवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि अनसूयवे ज्ञानं विज्ञानसहितं यज्ञत्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धाना पुरुषा धर्मस्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि
मया तदमिदं सर्वं जगत् व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु स्थितः न च मत्स्थानि भूतानि पश्य मे योगमेश्वरम् भूतभृत् न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र को महान् तथा सर्वाणि भूतानि मत्स्थानित्युद्धारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामपष्टभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां न तानि कर्माणि निबध्नन्ति धनञ्जय आसीनम् असक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः श्रूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषं तन्माश्रितं परं भावम् अजानन्तो मम भूतमहेश्वरम् मोघाशामोघकर्माणो मोघज्ञानविचेतसः राक्षसेवासुरीं चैव प्रकृतिं मोहिनीं श्रुता महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रितः भजन्ते मनसो ज्ञात्वा भूतादिमव्ययम् सततं कृत्यन्तो मां यतन्तश्च दृढव्रतः नमस्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वधाहम् अहमौषधं मन्त्रोऽहम् अहम् एवाज्यम् अहम् अग्निरहं पुत्रं पिताहं तस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार साम्यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः सुहृत् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययं ताप्यं तपाम्य अहं वर्षं निगृणं मैं इतने हंस रहा हूँ इस बात पर कि भगवान कहते अहम और मम की भावना से मुक्त हो जाना चाहिए और कितना अहम भावना रखे अहम ये अहम वो अहम एवरीथिंग अहम आज मैं पहली बार नोटिस कर रहा है ना आपने नोटिस किया अहम मैं अरे सब कुछ अहम अरे त्यागो उस अहम और मम की भावना को एनीवेज बोलिए हमको अच्छा लगा सुन बोलिए तपाम में हम वर्षम बोलिए तपाम वर्षं निगृह्यम् उत्सृजामि च अमृतं चैव मृत्युश्च सदश्च चाहम् अर्जुन त्रैविध्यमां सोपमः पूतपापाय येरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिव्यदेव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं विभाम्यहम् येऽपि अन्यदेवता भक्ता यजन्ते श्रद्धयान्वितः तेऽपि मामेव कौन्तेय यजन्त अविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च मन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्य यान्ति मद्या जनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं
भक्तिर्भृतम् अश्नामि प्रयतात्मनः यत् करोषि यदश्नासि यज्जुयोषि यदा तदासि यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धने संन्यास योगयुक्तात्मा विमुक्तो मामुपैष्यसि सम्मोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेवश्च मन्तव्यः सम्यक् व्यवस्थितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थः व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणः पुण्या भक्ता राजर्षयस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मध्याजीमां नमस्कुरु मामिवश्यसि युक्ते त्वम् आत्मानं मत्परायणः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे राजविद्या राजगुरुयोगो नाम नवमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। प्रसन्नता हो रही कि जब मैंने इससे पहली बार किया था तो मुझे सारे श्लोक बोलने पड़े थे। इट वॉज नॉट गुड, नॉट अ गुड आइडिया। अभी बहुत इम्प्रूवमेंट हुआ है। आज सब लोग हमारे गिरिराज जी के सामने, सब लोग की आवाज़, सबकी आवाज़ गिरिराज जी को सुनाई पड़ रही है। यहाँ पर ध्यान रखिएगा, वेरी वेरी इंपॉर्टेंट। गिरिराज जी, शालिग्राम जी, तुलसी जी, सब लोग सुनाएंगे, सब लोग सुन रहे हैं आपकी बात कि हर दिन एक अध्याय का पारायण करेंगे, यानी कि 18 दिन में 18 अध्याय हो जाएंगे। सो दैट अब अगली साल तक हम सब लोग अगर जिंदा रहे तो हमारे पास 18 लोग होने चाहिए। और ये नहीं कि प्रभु जी हमको खाली 12th चैप्टर चाहिए, जैसे 20 श्लोक हैं, ये नहीं है। जिसको पूछ रहे हैं 12वां अध्याय या 15वां अध्याय जैसे 20 श्लोक है, नहीं 20 श्लोक नहीं। जो लोग भी जपा जी में है, दे मस्ट रिपोर्ट एवरी डे न्यू चैप्टर। और गीता पारायण ग्रुप है, उसमें सारे श्लोक आपके पास रखे हैं। आपके पास फोन तो है, मान लीजिए गीता नहीं तो फोन तो है, फोन से आप आराम से सबको खींचेगा। सारे अध्याय आपके हाथ पे, टिप्स पे रहने चाहिए। ये बोल सकते, वो नहीं बोल सकते। आई एक्सपेक्ट फ्रॉम डिवोटीज। अभ्यास करेंगे सब कुछ हो जाएगा, ठीक है। ओके, 10 चैप्टर विल बी डन बाय शैली शुक्ला माता जी। प्लीज डू। श्री भगवान भय भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुर्गणाः प्रभवं न महर्षयः अहम् आदिर्हि देवानां महर्षीणां च सर्वशः यो माम् अजमनादिं च वेत्ति लोकमहेश्वरम् असमूढः समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भवमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यशः भवन्ति भावा भूतानां मत एव पृथक्विधः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमः प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो विकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधः भावसमन्वितः मच्चित्तः मद्गत प्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सतयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषाम् एवानुकम्पार्थम् अहम् अज्ञानं तमः नाश्याम् आत्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच
परम ब्रह्म परम धामं पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवऋषिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देव न दानवः स्वयं एवात्मनात्मानं वेत्थ त्वं पुरुषोत्तमं भूतभावन् भूतेश देव देव जगत्पते वक्तुम् अहस अशेषेण दिव्य हि आत्मविभूतया याभिर्विभूतिर्भिर्लोकान् इमांस्त्वां व्याप्य कथं विद्यामहं योगिंस्त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयोऽसि भगवन्मया विस्तरण्यात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्य हि आत्मविभूतया प्राधान्त्यः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्मै अहम् आत्मा गुणाकेश सर्वभूताशय स्थितः अहम् आदिश्च मध्यं च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुत्तामस्मि नक्षत्राम् अहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासुवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वेत्तेषु यक्ष राक्षसां वसूनां पावकश्चास्मि मेरुशिखरणाम् अहम् पुरोधंसा च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनाम् अहं स्कन्दः सरसाम् अस्मि सागरः महर्षिणां भृगुरां गिराम् अस्म एकम् अक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां वृषीणां च नारदः गन्धर्वाणां चित्रार्थः सिद्धानां कपिलो मुने उच्छैश्रवसम् अश्वानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं व्रजं धेनूनाम् अस्मि कामधुक् प्रजनश्चास्मि कन्दर्प सर्पाणाम् अस्मि वासुकी अनन्तश्च अस्मि नागानां वरुणो यात् साम् अहं पितॄणाम् अर्यमा चास्मि यं संयमताम् अहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयताम् अहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणाम् पवनः पवतामस्मि रामो शस्त्रभृताम् अहं जषाणां मकरश्चास्मि स्तोत्रसाम् अस्मि जानवी सर्गाणाम् आदिरनन्तश्च मध्यं चैवाहम् अर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदताम् अहम् अक्षराणाम् अकरोऽस्मि द्वन्द्व सामासिकस्य च अहम् एवाक्षरः कालो धाताहं विश्वतोमुखः मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिर्श्रीर्वाक् नारीणां स्मृतिर्मेधा धृतिशमा बृहत्सां तथा सां नामयत्री छन्दसाम् अहम् मासानां मार्गेशोऽहम् ऋतूनां कुस्माकरः द्युतचल्यताम् अस्मि तेजस्तेजस्व्यम् अहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वताम् अहम् ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनाम् अप्यहं व्यास कवीनाम् उष्णा कवि दण्डोदम्यताम् अस्मि नीतिरस्मि जिगीषिताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवताम् अहम् यच्चापि सर्वभूतानां बीजं तद् अहम् अर्जुन न तदस्ति विना यत्स्यान् मया भूतं चराचरम् नान्तोऽस्मि मम दिव्यानां विभूतीनां परन्तप एष तुदेशतः प्रोक्तो विभूतिर्विस्तरो मया यद्यद् विभूतिमितसत्त्वं श्रीमत् ऊर्जितमेव वा तत्तद् एवागच्छ त्वं मम तेजोशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याम् अहम् इदं कृत्स्नम् एकांशेन स्थितो जगत् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे विभूति योगो नाम 10मो अध्याय।
हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण। मेरे को बोला। अर्जुन उवाच मदनुग्रहाय परमं गुह्यम् अध्यात्म संगीतं यत्त्वयुक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्षः महात्म्यपि चाव्ययम्। एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया दृष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्री भगवान उवाच पश्य मे पार्थ रूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चर्याणि भारत। इह कस्तं जगत्कृष्णं पश्यात् सचराचरं मम देहे गुणाकेश यच्चान्यद्द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम् अनन्यैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम्। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद् युगपद उत्थिता यदि भासदृशी सा स्याद् भासस्तस्य महात्मनः। तत्रैकस्तं जगत्कृष्णं प्रविभक्तम् अनेकधा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तदा। ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वान् मृगांश्च दिव्यान्। अनेकबाहुदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम्। नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तम्। पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कातिथिमप्रमेयम्। त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम्। त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम्। द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रविथितं महात्मन्। अमीहि त्वां सुरसङ्घा विशन्ति केचित् भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीति उक्त्वा महर्षि सिद्धसङ्घा स्तुवन्ति त्वां स्तुतिभिः पुष्कलाः। हो जाएगा तो सेक पिएंगे। रुद्रादित्यो वसवो ये च साध्या विश्वेश्विनौ मरुतजोष्मपाश्च। गन्धर्व यक्षासुर सिद्ध संघा वीक्षन्ति त्वां विस्मिताश्चैव सर्वे। रूपं महते बहुवक्त नेत्रं महाबाहो बहुबाहुरुपादं। बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रवितथास्तताहम्। नभस्पृशं दीप्तमनेकवर्णं व्यक्ताननं दीप्तविशालनेत्रम्। दृष्ट्वा हि त्वां प्रविततान्तरात्मा धृतिं न विन्दामि शमं च विष्णो। द्रष्टाकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि। दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास। अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः। भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः।
वक्त्राणि ते त्वरमाणा विशन्ति द्रष्टा करालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवो अम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामिन्द्रलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगाः लीलीहसे ग्रसमानः समन्तान् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रं भासस्तवोग्रः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। श्री भगवान वाचा कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः कृतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थितः प्रयत्निकेषु योधा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वाष्ट्रुन् भुङ्क्ष्व राज्यं समृद्धम् मय्यैव ते निहिताः पूर्वमेव निमित्त भात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यान्यपि योधवीरान् मया हतास्त्वं जहिमा वितिष्ठा युद्धस्व जेतासि रणे सपत्नान्। संजय उवाच इति श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगदगदं भीतः प्रणम्य। अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहर्षत्य अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन नमरन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणस्त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वां प्रपितामहश्च नमो नमस्तेऽस्तु स्तुहस्तकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामित विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानां तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासन भोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तच्छामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यधिकः कुतोऽन्यो लोकत्रयेऽप्य प्रतिमप्रभावः तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्यु प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रविथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्री भगवान वाच मया प्रसन्नेन तवानेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे तदन्येन न दृष्टपूर्वम् न व्यज्ञादयनेर्न दानेर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं त्रिलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरम् इदृङ्ममेदम् व्यपेतभिप्रीतमनः पुनस्त्वं तदेव मेदरूपम् इदं प्रपश्य। संजय उवाच इदम् इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा
अर्जुनवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृतः सचेतः प्रकृतिं गतः। श्री भगवान वाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा नादानेन चेज्जया शक्यम् एव विधो दृष्टवानसि मां यथा। भक्त्या तु अनन्या शक्य अहमेवं विधो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। मत् कर्म कृन मत् परमो मद्भक्ता संगवर्जितः निर्वैर सर्वभूतेषु यः स मामेति पाण्डव। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे विश्व रूप दर्शन योगो नाम एकादशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। So Sheetal Mataji will be doing 12th and then 13th will be done by Radha Kinkari Mataji, 14th will be done by Smriti Mataji and then after that 15th प्रभु जी करेंगे हमारे सुमुख प्रभु, ये सब रिक्वेस्ट रहेगा। सो शीतल माता जी प्लीज स्टार्ट। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरम् अव्यक्तं तेषां के योगवित्तमाः। श्री भगवान उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मतः। ये त्वक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गम अचिन्त्यं च कूटस्थम् अचलं ध्रुवम्। सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकर्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धर्ता मृत्संसारसागरात् पवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छां तु धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथ अप्यशक्तोऽसि कर्तुं मधुयोगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम्। अत्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। तस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसङ्गविवर्जितः। तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे।
बोल ही जा रहा हूँ मैंने अनम्यूट ही नहीं किया, सॉरी। मैं कह रहा हूँ कि राधा किंकरी माता जी नहीं दिखाई पड़ रही हैं, तो आप प्लीज वर्षबानी माता जी आप शुरू कीजिए 13 हैं। कहाँ है राधा? हाथ हाथ नहीं पड़ा, एक मिनट उठाइए। वेरी राधा किंकरी माता जी, अरे देर देर मतलब अब हाथ खड़ा कर रही हैं, ओके। इसका मतलब यू आर नॉट देयर ना? अच्छा नहीं, मेरी आवाज नहीं है, मैं अनम्यूट था। कहाँ है? हाँ बोलिए माता जी, राधा किंकरी माता जी, प्लीज स्टार्ट। हरे कृष्णा प्रभुजी। प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद् वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव। नेट कनेक्शन लग रहा है बहुत डाउन है माता जी। अच्छा ठीक है बोलिए बोलिए। श्री भगवान शरीरं कौन्तेय क्षेत्रम् इत्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विदेह। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारतं। क्षेत्रज्ञो ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यत्याद्यच्च यद्विकारी यत्तश्च यत् स च यो यत् प्रभावश्च तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत् प्रभावश्च तत्समासेन मे शृणु। आगे बढ़िए। ऋषिभिः छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चिते। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतनाधति एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। अमानित्वम् अदम्भित्वम् अहिंसा शान्तिर् आर्जवम् आचार्योपासनं च शौचं स्थैर्यम् आत्मनिविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम्। असक्तिरनभिष्वङ्ग पुत्रदारगृहादिषु नित्यं समचित्त्वम् इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि। अध्यात्मज्ञाननिष्ठत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यदतोऽन्यथा। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतम् अश्नुते अनादिमत्परं ब्रह्म न सदुच्यते। सर्वतः पाणिपादं तत् सर्वतोषि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वम् अवत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृत्यैव निर्गुणं गुणभोक्त्य च। बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद् अविज्ञेयं दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तम् इव च स्थितं भूतभक्त च तज्ज्ञेयं कृष्णो प्रभविष्णु च। ज्योतिषाम् अपि तज्ज्योतिस्तमसः परम् उच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य वितिष्ठितम्। तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त इति क्षेत्रं not ज्ञेयम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः। एतद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यनादि उभावति विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते सुखदुःखानां भोक्तृत्वे हेतुरुच्यते।
पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोष्य तद् असत् योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति किञ्चित् आत्मानम् आत्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्व एवम् अजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातिचरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् तत्त्वं क्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व अविनश्यन्तं यः पश्यन्ति स पश्यति समं पश्यन् हि सर्वत्र संवस्थितम् ईश्वरं न हीनस्य आत्मानमानं ततो याति परां गतिम् प्रत्यत्येव च कर्माणि क्रियमाणानि सर्वशः यः पश्यत्यस्तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायम् अव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौम्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथा आत्मा नोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं ये विदुर्यान्ति ते परम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे प्रकृतिपुरुषविवेकयोगो नाम त्रयोदशोऽध्यायः। कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. So now श्रीभगवानुवाच परं भूया प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज ज्ञात्वा मुनः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्मयम् अगातः सर्गेऽपि नोपजायन्ते प्रलये नावतन्ति च मम योनिर्महत् ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भव सर्वभूतानां ततो भवति भारतः सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदपिता सत्वं रजस्तम इति गुणा प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्सत्वं निर्बलत्वात् प्रकाशम् अनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोर्गात्मकं विद्धि तृषां सङ्गसम्भुवम् तन्निबध्नान्ति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वम् अज्ञानजनं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस तना निबध्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे संयुज्यत रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा
सर्वद्वारेषु देहिस्मिन् प्रकाशोपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं स्मृत्यत लोभा प्रवृत्ति आरम्भः कर्मणाम् अशमः स्प्रिया रजसि तानि जायन्ते विवृधे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तस्मानि जायन्ते विवृधे कुरु नन्दन यदा सत्त्वे प्रवृत्ते तु प्रलये कृत तदोत्तम विदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि योनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्बलं फलं रजस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च उद्धर्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्था अधो गच्छति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वृत्ति मद्भावं सोऽधिगच्छति गुणान् एतान् तित्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतम् अश्नुते अर्जुन उवाच कैरलिङ्गस्त्रीन् गुणान् एतान् अतीतो भवति प्रभो किमाचार कथं तैश्चैतां स्त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवक्तिं च मोहमेव च पाण्डव न द्वेष्टि समवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्ते इत्येवं यो वितिष्ठति नेगते समा दुःख सुख स्वस्थ समालोष्टाश्च काञ्चनः तुल्यप्रिया प्रियो धीरस् तुल्यनिन्दात्मसंस्तुतिः महानुपमानयोस् तुल्यस्य तुल्यो मित्रारिपक्षयोः सर्वारम्भ प्रतित्यागी गुणातीत स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीतयान् ब्रह्म भूया कल्पते ब्रह्मणो हि प्रविष्टाहम् ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च बोलिए सुखस्य कान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे गुणत्रय विभागयो योगो नाम चतुर्दशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। सुमत प्रभु प्लीज चैंट। श्री भगवान वाच ऊर्ध्वमूलं मदा साकम् अस्वत्थं प्राहुर्वयम् छन्दांसि यस्य प्रणानि वेद स वेदवित् अधश्च धर्वं पृष्ठास्तस्य शाखा गुणा प्रवृद्धा विषया प्रवालः अधश्च मूलाननुसन्ततानि परमाणि गम्भीरे रूपमस्य ततोपलभ्यते नान्तो न चापि न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् सस्तेन दृढेन चित्वा तत्परिमार्गितव्यं यस्मिन् गता निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसता पुराणी निर्माणमोहाजितसङ्गदोषा आध्यात्मिका विनिवृत्तकामा द्वन्द्वैर्मुक्ता सुखदुःखसंज्ञैर्गच्छन्तो पदमप्येयं तत् न सूर्यो न शशाङ्केन पावका यद्गत्वा न निवर्तन्ते तद्धाम परमं मम।
ममेवांशो जीवलोके जीवभूतः सनातनः मनः सस्तानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वा आप्नोति यच्चाप्युत्प्राप्तीश्वरः गृहीत्वैतान् संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायमुपसेवते उत्क्रामन्तं सितं वापि भुञ्जानं वानुमान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्तात्मन्यवस्थितं यतन्तोऽप्यगतात्मानो नैनं पश्यन्ति चेतसा यदादित्यगतं तेजो जगतं भासयेऽखिलं यच्चन्द्रमसि यच्चाग्नो तस्य ज्योतिर्महात्मकम् रामाविशेषभूतानि धारयाम्य अहम् ओजसा पुष्णामि चौषधी सर्वा सोमो विश्वारसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापान समायुक्तं पचाम्य चतुर्विधम् सर्वस्य चाहं इति सन्निविष्टो मत्तः स्मृतिर्ज्ञानपोहनं च वेदेषु सर्वे अहमेव वेद्यो वेदान्तकृतवेदविदेव चाहम् द्वामिमो पुरुषो लोके क्षरश्चाक्षरी च क्षर सर्वाणि भूतानि कूटस्थोऽक्षरमुच्यते उत्तमः पुरुषस्त्वन्या परमात्मेत उदाहृता यो लोकत्रयमविश्य विभक्तिव ईश्वरः यस्मादक्षरं तीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतिथा पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमः स सर्वस्ति मां सर्वभावेन भारत इति गुह्येतमं शास्त्रम् इदम् उक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतस्य भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे योगनां पंचदशाध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्णा। एक निवेदन है कि जब आप लोग अभ्यास कीजिएगा तो हम लोग गीता पुराण ग्रुप उसमें हर श्लोक को बोल के बताया गया है, तो उससे आप लोग अपना और उच्चारण अच्छा कर सकते हैं, और अच्छा सब लोग अच्छा कर सकते हैं। इस प्रकार से अभ्यास कर सकते हैं कि करता है तो श्री वल्लभा देवी माता जी फॉर 16th चैप्टर। श्री भगवान उवाच अभयं सत्व संशुद्धिर ज्ञान योग व्यवस्थिता दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यम अक्रोधस त्यागा शांति अभयशुनम दया भूतेषु अलोलुप्तम मार्दवम हीरचापलम तेजा क्षमाधृति शौचम अद्रोहो नातिमानिता भवन्ति संपदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधा पारुष्यम् एव च अज्ञानं च विजातस्य पार्थ सम्पदम् आसुरीं दैवी सम्पद् विमोक्षाय निबन्धायासुरी मता मा शुचा सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वैभूत सर्वो लोकस्मिन् दैव आसुर एव च दैवो विस्तर्षा प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगत् आहुर अनीश्वरम् अपरस्परं सम्भूतं किम् अन्यत् काम हेतुकम् एतां दृष्टिम् अवष्टभ्य नष्टात्मनो लिप्य बुद्धया प्रभवन्ते उग्र